त्रिपुरसुन्दरी अष्टकम्। कदम्बवनचारिणी मुनिकदम्बकादम्बिनीं नितम्बजितभूधरां सुरनितम्बिनीसेवितां नवाम्बुरुहलोचनामि बिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। कदम्बवनवासिनीं कनकवल्लकीधारिणीं महार्हमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणीं विषधरोचनाचारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। कदम्बवनशालया कुचभरोल्लसन्मालया कुचोपमितशैलया गुरुकृपालय सद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घननीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थितां षडम्बुरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। कुचाञ्चितविपञ्चिकां कुटिलकुन्तलालङ्कृतां कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसिजारिसम्मोहिनीं मतङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये। स्मरेत् प्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मदविघूर्णनेत्राञ्चलां घनस्तनभरोत्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। सकुङ्कुमविलेपनामलकचुम्बि कस्तूरिकां समन्दहसितेक्षणां शशरचापपाशाङ्कुशाम् अशेषजनमोहिनीं अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविदो स्मराम्याम्बिकां पुरन्दरपुरन्द्रिकाचि कुरबन्धसैरेन्द्रिकां पितामहपतिव्रता पटुपटीरचर्चारतां मुकुन्दरमणीयमणिलसदलङ्क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूटिका चेटिकाम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ त्रिपुरसुन्दरीमष्टकम्।